दैवीश्च मानुषीश्च अहोरात्रे मे कल्पेताम् अर्धमासा मे कल्पन्ताम् मासा मे कल्पन्ताम् ऋतवो मे कल्पन्ताम् संवत्सरो मे कल्पताम् तृप्तिरसि कल्पताम् मे आशानान् द्वाशापालेभ्यः चतुर्भ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यः विधेम हविषा वयम् भजतां भागी भागम् मा भागो भक्ता निरभागं भजामः अपस्पिन्वा ओषधीर्जिन्वा द्विपात्पाहि चतुष्पादवा दिवो वृष्टिमेरया ब्राह्मणानामिदगो हरिः सोम्यानागो सोमपीठिना निर्भक्तो ब्राह्मणः नेहा ब्राह्मणस्यास्ति समङ्गां घृतेन समादित्यैर्वसुभिः सम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरङ्गाम् दिव्यन्नभो गच्छतु यत्स्वाहा इन्द्राणी वा विधवा भूयासम् अदितिर्वसुपुत्रा अस्थूरित्वा गार्हपत्या उपनिषदे सुप्रजास्त्वाया संवत्नी पत्या सुकृतेन गच्छताम् यज्ञस्य युक्तो धुर्यावभूताम् संजानानो विदहतामरातीः दिविज्योतिरजनमारभेताम् दशते तनुवो यज्ञयज्ञियाः ताः प्रीणातु यजमानो घृतेन नारिष्ठयोः प्रशिशमीणमानः देवानां दैव्येऽपि यजमानो मृतो भूत् यं वां देवा अकल्पयन् ऊर्जो भागवंशक्रतो एतद्वान्तेन प्रीणानि तेन तृप्यतमगोहौ अहं देवानागो सुकृतामस्मि लोके ममेदमिष्टन्न मिथुर्भवाति अहं नारिष्ठावनुयजामि विद्वान् अदाभ्यामिन्द्रो अदधाद्भागधेयम् अदारसद्भवत देव सोमा अस्मिन् यज्ञे मरुतो मृडदानः मानो विददभिभावो अशस्तिः मानो विदद्वृजनाद्वेष्याय ऋषभं वाजिनं वयम् पूर्णमासं यजामहे स नो दोहतागो सुवीर्यम् प्रायस्पोषको सहस्रिणम् प्राणाय सुराधसे पूर्णमासाय स्वाहा अमावास्या सुभगा सुषेवा धेनुरिव भूय आप्यायमाना सा नो दोहतागो सुवीर्यम् प्रायस्पोषको सहस्रिणम् अपानाय सुराधसे अमावास्यायै स्वाहा अभिस्तृणीः परिधेहि वेदिम् जामिं माहि कुंसीरमयाशयाना होतृषदना हरिताः सुवर्णाः निष्का इमे यजमानस्य ब्रध्ने परिस्तृणीत परिधत्ताग्निम् परिहितोऽग्निर्यजमानं भुनक्तु अपागोरसहोषधीनागो सुवर्णः निष्का इमे यजमानस्य सन्तु कामदुघाः अमुत्रामुष्मिल्लोके भूपते भुवनपते महतो भूतस्य पते ब्रह्मानन्दा वृणीमहे अहं भूपतिरहं भुवनपतिः अहं महतो भूतस्य पतिः देवेन सवित्रा प्रसूत आर्त्विज्यं करिष्यामि। देव सवितरेतं त्वा वृणते बृहस्पतिं दैव्यं ब्रह्माणम् तदहं मनसे प्रब्रवीमि मनो गायत्र्यै गायत्री त्रिष्टुभे त्रिष्टुभ् जगत्यै जगत्यनुष्टुभे अनुष्टुभ् पङ्क्ति पङ्क्तिः प्रजापतये प्रजापतिर्विश्वेभ्यो देवेभ्यः विश्वे देवा बृहस्पतये बृहस्पतिर्ब्रह्मणे ब्रह्म भूर्भुवः सुवः बृहस्पतिर्देवानां ब्रह्मा अहं मनुष्याणां बृहस्पते यज्ञं गोपाय इदं तस्मै हर्म्यं करोमि यो वो देवाश्चरति ब्रह्मचर्यम् मेधावी दिक्षु मनसा तपस्वी अन्तर्दूतश्चरति मानुषेषु चतुष्शिखण्डायुवतिः सुपेशाः घृतप्रतीका भुवनस्य मध्ये मर्मृज्यमाना महते सौभगाय मह्यं धुक्ष्व यजमानाय कामान् भूमिर्भूत्वा महिमानं पुपोष ततो देवी वर्धयते पयागोंसि यज्ञया यज्ञं विजयन्ति शञ्च ओषधीराप इह शक्वरीश्च यो मा हृदा मनसा यश्च वाचा यो ब्रह्मणा कर्मणा द्वेष्टि देवाः यश्रुतेन हृदयेनेष्णता च तस्येन्द्रवज्रेण शिरश्छिनद्मि पूर्णामृतप्रथमानग्रस्यानम् देवेभ्यो दुष्टको सदनाय बर्हिः स्वर्गे लोके यजमानको हि देहि मान्नागस्य पृष्ठे परमे व्योमन् चतुष्शिखण्डायुवतिः सुपेशाः घृतप्रतीका वयुनानि वस्ते सा स्तीर्यमाणा महते सौभगाय सा मे धुक्ष्व यजमानाय कामान् शिवा च मे शक्मा चैधि स्योना च मे सुषदा चैधि ऊर्जस्वती च मे पयस्वती चैधि इषमूर्जं मे बिन्वस्व ब्रह्मतेजो मे बिन्वस्व क्षत्रमोजो मे बिन्वस्व दिशं पुष्टिं मे बिन्वस्व आयुरन्नाद्यं मे बिन्वस्व प्रजां पशून् मे बिन्वस्व अस्मिन् यज्ञ उपभूय इन्नु मे अविक्षोभाय परिधीं दधामि धर्ता धरुणो धरीयान् अग्निर्द्वेषागोऽसि निरुतो न दाति विच्छिनद्विविधतेभ्यागो सपत्नान् जातान् भ्रातृव्यान् ये च जनिष्यमाणाः विशो यन्त्राभ्यां यथमाम्येनान् अहग्निस्वानामुत्तमोऽसानि देवाः विशो यन्त्रेण दमाने अरातिम् विश्वं पाप्मानममजं दुर्मरायुम् सीदन्ती देवी सुकृतस्य लोके धृती स्थो विधृती स्वधृती प्राणान्मयि धारयतम् प्रजां मयि धारयतम् पयोन्मयि धारयतम् अयं प्रस्तर उभयस्य धर्ता धर्ता प्रयाजानामुतानो याजानाम् सदाधार समिधो विश्वरूपाः तस्मिन् श्रुतो अध्यासादयामि आरोह पथो दुहुते भजानान् यत्र ऋषयः प्रथमजाये पुराणाः हिरण्यवक्षा जिरा संभृताङ्गा महासिमा सुकृतां यत्र लोकाः अवाहं बाध उपभृता सपत्नान् जातान् भ्रातृव्यान् ये च जनिष्यमाणाः दोहे यज्ञको सुदुघामिव धेनुम् अहमुत्तरो भूयासम् अधरे मत्सपत्नाः यो मा वाचा मनसा दुर्मरायुः हृदारादीयादभिदासदग्ने इदमस्य चित्तमथरं ध्रुवायाः अहमुत्तरो भूयासम् अधरे मत्सपत्नाः अशभोशिषाक्वरः घृताचीनागो सोनुः प्रियेण नाम्ना प्रिये सदसि सीदा स्योनो मे सीद सुषदः पृथिव्याम् पृथिवी प्रजया पशुभिः सुवर्गे लोके दिवि सीद पृथिव्यामन्तरिक्षे अहमुत्तरो भूयासम् अधरे मत्सपत्नाः। इयग्स्थाले घृतस्य पूर्णा अच्छन्नमया शतधार उत्सः मारुतेन शर्मणा देव्येन यज्ञोऽसि सर्वतः श्रुतः सर्वतो मां भूतं भविष्यच्छ्रयताम् शतं मे सन्वाशिषः सहस्रं मे सन्तु सूनृताः इरावतीः पशुमतीः प्रजापतिरसि सर्वतः श्रुतः सर्वतो मां भूतं भविष्यच्छ्रयताम् शतं मे सन्वाशिषः सहस्रं मे सन्तु सूनृताः इरावतीः पशुमतीः इदमिन्द्रियममृतं वीर्यम् अनेनेन्द्राय पशवो चिकित्सन् तेन देवा अवतोपमाम् इहेशमूर्जं यशः सह ओजस्सनेयम् श्रुतं मयि श्रयताम् यत्पृथिवीमचरत्तत्प्रविष्टम् येनासिञ्चद्बलमिन्द्रे प्रजापतिः इदं तच्छुक्रं मधुवाजिनीवत् येनोपरिष्टादधिनान्महेन्द्रम् दधिमान्धिनादु अयं वेदः पृथिवीमन्वविन्दत् गृहासतीं गहने गह्वरेषु सविन्दतु यजमानाय लोकम् अच्छिद्रं यज्ञं भूरिकर्मा करोतु अयं यज्ञः समसदद्धविष्मान् अचासाम्ना यदुषा देवताभिः तेन लोकान् सूर्यवतो जयेम इन्द्रस्य सख्यममृतत्वमश्याम् यो नः कनीय इह कामयाति अस्मिन् यज्ञे यजमानाय मह्यम् अपदमिन्द्राग्ने भुवनान्नुदेताम् अहं प्रजां वीरवतीं विधेय अग्ने वाजिदित् वाजन्ता सरिष्यन्तम् वाजन्त्येष्यन्तम् वाजिनं वाजिदितम् वाजजित्यायै सम्मार्ज्मि अग्निमन्नादमन्नाद्याय उपहोतोद्योः पिता उपमान्योः पिता ह्वयताम् अग्निराग्नीध्रात् आयुषे वर्चसे जीवात्ते पुण्याय उपहोता पृथिवी माता उपमां माता पृथिवी ह्वयताम् अग्निराग्नीध्रात् आयुषे वर्चसे जीवात्ते पुण्याय मनोज्योतिर्दुषतामाज्यम् विच्छिन्नं यज्ञकोशमिमं दधातु बृहस्पतिस्तनुतामिमन्नः विश्वे देवा इह मादयन्ताम् यन्ते अग्नः वृष्टामि अहं वाक्षिपितश्चरन् प्रजां च तस्य मूलं च नीतैर्देवानि पश्यत अग्नेयो नोऽभिदासति समानो यश्चरिष्यः युद्धस्येव प्रक्षायतः मादस्योच्छेषि किञ्चन यो मां द्वेष्टि जातवेदः यञ्चाहं द्वेष्मि यश्च माम् सर्वागुस्तानग्ने सन्दः यागश्चाहं द्वेष्मि ये च माम् अग्ने वाजजित् वाजन्ता ससर्वागोसम् वाजञ्जिगिवागोसम् वाजिनं वाजजितम् वाजजित्यायै सम्मार्ज्मि अग्निमन्नादमन्नाद्याय वेदिर्परिः श्रुतको हविः यद्भः परिधयः श्रुतः आज्यं यज्ञार्चो यजुः याज्याश्च वषट्काराः सम्मे सन्नतयो नमन्ताम् यद्वसन्नहने हुते दिवः क्षीरो वदतः पृथिव्या अध्युत्थितः तेन सहस्रकाण्डेन विषन्तको शोचयामसि विषन्मे बहुशोचतु ओषधेमो अहगोषितम् यज्ञ नमस्ते यज्ञ नमो नमस्ते यज्ञ शिवेन मे सन्तिष्ठस्व स्योनेन मे सन्तिष्ठस्व सुभूतेन मे सन्तिष्ठस्व ब्रह्मवर्चसेन मे सन्तिष्ठस्व यज्ञस्यध्यमनुसन्तिष्ठस्व उपते यज्ञ नमः उपते नमः उपते नमः त्रिष्फले क्रियमाणानां योऽन्यङ्गो अवशिष्यते रक्षसां भागधेयम् आपस्तत्प्रवहतादितः उलूखले मुसले यच्च शूर्पे आशिश्लेषदृशद यत्कपाले अवपृषो विपृषः संयजामि विश्वे देवा हविर्जञ्जुषन्ताम् यज्ञे या विपृषः सन्ति बह्वीः अग्नौ ताः सर्वाः स्विष्टाः सुहृदा जुहोमि उद्यन्नद्यमित्रमः। सपत्नान् मे अनीनशः दिवैनान् विद्युता जहि निम्रोचन्नधरान् कृधि उद्यन्नद्य विनो भज पिता पुत्रेभ्यो यथा दीर्घायुत्वस्य हेशिषे तस्य नो देहि सूर्य उद्यन्नद्य मित्रमः आरोहन्नुत्तरान्दिवम् लोकम् मम सूर्य हरिमाणम् च नाशय शुकेषु मे हरिमाणम् रोपणाकासु दध्मसि अथो हारिद्रवेषु मे हरिमाणन्यदध्मसि उदगादयमादित्यः विश्वेन सहसा सह विशन्तम् मम रन्धयन्नो मो अहम् द्विषतो रथम् यो नश्यपादशपतः यश्च नश्यपदश्यपात् उषाश्च तस्मै निमृक्च सर्वम् पापको समोहताम् यो नः सपत्नो यो रणः मर्तोऽभिदासति देवाः यद्भस्येव प्रक्षायतः मातस्योच्छेष किञ्चन अवसृष्टः परापद शरो ब्रह्मसघोषितः गच्छामित्रान् प्रविश मैषाम् कञ्चनोच्छिषः सक्षेदम् पश्य विधर्तरिदम् पश्य नाकेदम् पश्य रमतिः परिष्ठा अर्धम् वरिशिष्ठम् अमृतायान्याहुः सूर्यो वरिष्ठो अक्षभिर्विभाति अनुद्या वा पृथिवी देवपुत्रे दीक्षासि तपसो योनिः तपोऽसि ब्रह्मणो योनिः ब्रह्मासि क्षत्रस्य योनिः क्षत्रमस्युतस्य योनिः अर्धमसि भूरारभे श्रद्धाम् मनसा दीक्षाम् तपसा विश्वस्य भुवनस्याधिपत्नीम् सर्वे कामा यजमानस्य सन्तो वातम् प्राणम् मनसान्वारभामहे प्रजापतिं यो भुवनस्य गोपाः स नो मृत्योस्त्रायताम् वात्मरोहसः ज्योग्जीवाजरामशीमहि इन्द्रशाक्वरगायत्रीम् प्रपद्ये ताम् ते युनज्मि इन्द्रशाक्वरतृष्टुभम् प्रपद्ये ताम् ते युनज्मि इन्द्रशाक्वरजगतीम् प्रपद्ये ताम् ते युनज्मि इन्द्रशाक्वरानुष्टुभम् प्रपद्ये ताम् ते युनज्मि इन्द्रशाक्वरभङ्गिम् प्रपद्ये ताम् ते युनज्मि आहम् दीक्षामर्हमृतस्य पत्नीम् गायत्रेण छन्दसा ब्रह्मणा च ऋतगो सत्ये धायि सत्यमृते धायि अनम् च मे सत्यम् च भूताम् ज्योतिरभूमगो सुवर्गमम् स्वर्गम् लोकम् नाकस्य पृष्ठम् ब्रह्मस्य विष्टपमगमम् पृथिवी दीक्षा तयाग्निर्दीक्षया दीक्षितः ययाग्निर्दीक्षया दीक्षितः तया त्वा दीक्षया दीक्षयामि अन्तरिक्षम् दीक्षा तया वायुर्दीक्षया दीक्षितः यया वायुर्दीक्षया दीक्षितः तया त्वा दीक्षया दीक्षयामि द्योर्दीक्षा तया दित्यो दीक्षया दीक्षितः यया दित्यो दीक्षया दीक्षितः तया त्वा दीक्षया दीक्षयामि दिशो दीक्षा तया चन्द्रमा दीक्षया दीक्षितः यया चन्द्रमा दीक्षया दीक्षितः तया त्वा दीक्षया दीक्षयामि आपो दीक्षा तया वरुणो राजा दीक्षया दीक्षितः यया वरुणो राजा दीक्षया दीक्षितः तया त्वा दीक्षया दीक्षयामि ओषधयो दीक्षा तया सोमो राजा दीक्षया दीक्षितः यया सोमो राजा दीक्षया दीक्षितः तया त्वा दीक्षया दीक्षयामि वाग्दीक्षा तया प्राणो दीक्षया दीक्षितः यया प्राणो दीक्षया दीक्षितः तया त्वा दीक्षया दीक्षयामि पृथिवी त्वा दीक्षमाणमनुदीक्षताम् अन्तरिक्षं त्वा दीक्षमाणमनुदीक्षताम् द्योस्त्वा दीक्षमाणमनुदीक्षताम् दिशस्त्वा दीक्षमाणमनुदीक्षन्ताम् आपस्त्वा दीक्षमाणमनुदीक्षन्ताम् ओषधयस्त्वा दीक्षमाणमनुदीक्षन्ताम् वाक्त्वा दीक्षमाणमनुदीक्षताम् अतस्त्वा दीक्षमाणमनुदीक्षन्ताम् सामानि त्वा दीक्षमाणमनुदीक्षन्ताम् यजोषि त्वा दीक्षमाणमनुदीक्षन्ताम् अहश्च रात्रिश्च कृषिश्च वृष्टिश्च। विशिष्टापतिश्च आपश्चौषधयश्च ऊर्जसोऽनृता च तास्मादीक्षमाणमनुदीक्षन्ताम् से रक्षे रक्षपिते हसीव देवानागो सुम्नो महतेरणाय साधस्थस्तनुवासं विशस्व पिते वैधिसो नव आसुषेवः शिवो मा शिवमानुष सत्यं म आत्मा श्रद्धा मे क्षितिः तपो मे प्रतिष्ठा सवितृप्रसूता मादिशो दीक्षयन्तु सत्यमस्मि अहं तदस्मि मनसि त्वमेतत् ममासि योनिस्तव योनिरस्मि ममैव सनुवः हव्यान्यज्ञे पुत्रः पित्रे लोकगुर्जातवेदः आयुह्वानः सुप्रतीकः पुरस्तात् अग्ने स्वायोनिमासीद साध्या अस्मिन् सभस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदत एकमिषे विष्णुस्त्वान्वेतु द्वे ऊर्जे विष्णुस्त्वान्वेतु त्रीणि व्रताय विष्णुस्त्वान्वेतु चत्वारि मायो भवाय विष्णुस्त्वान्वेतु पञ्च पशुभ्यो विष्णुस्त्वान्वेतु षड्रायस्पोषाय विष्णुस्त्वान्वेतु सप्त सप्तभ्यो होत्राभ्यो विष्णुस्त्वान्वेतु सखायः सप्तपदा अभूम सक्षन्ते गमेयम् सक्षाद्देवायोषम् सक्षान्मेवायोष्ठाः सासि सुब्रह्मण्ये तस्यास्ते पृथिवीपादः सासि सुब्रह्मण्ये तस्यास्तेऽन्तरिक्षं पादः सासि सुब्रह्मण्ये तस्यास्ते द्यौः पादः सासि सुब्रह्मण्ये तस्यास्ते दिशः पादः परोरजास्ते पञ्चमः पादः सा न इषमूर्जम् धुक्ष्व वेद इन्द्रियम् ब्रह्मवर्चसमन्नाद्यम् विमे तापयस्वतीम् देवानाम् धेनुको सुदुघामनपस्फुरन्ति इन्द्रः सोमम् पिबतु क्षेमो अस्तु नः इमान्नरा कृणुत वेजमेत्य वसुमतीको रुद्रवतीमादित्यवतीम् अश्वन्दिवः नाभा पृथिव्याः यथायं यजमानो नरिष्येत् देवस्य सवितुः सवे चतुःशिखण्डाय पतिः सुपेशाः घृतप्रतीका भुवनस्य मध्ये तस्यागो सुपर्णावधियो निविष्टौ तयोर्देवानामधिभागधेयम् अपजन्यम् भयन्नुदा अपचक्राणि वर्तया गृहगो सोमस्य गच्छतम् तवा उभेतन्वयसे नरिष्यसि देवागो इदेषु पथिभिः सुगेभिः यत्र यन्ति सुकृतो नापि दुष्कृतः तत्र त्वा देवः सविता दधातु जगस्य बालेन सह शुक्रं ज्योतिरजायत तन्नः परुषददिग्विषः अग्ने वैश्वानरः स्वाहा यस्माद्भीषावासिष्ठाः ततो नो अभयं कृधि प्रजाभ्यः सर्वाभ्यो मृड नमो रुद्राय मेधुषे यस्माद्भीषान्यशतः ततो नो अभयं कृधि प्रजाभ्यः सर्वाभ्यो मृड नमो रुद्राय मेधुषे उदुस्ततिष्ठ प्रतितिष्ठ मारुषः मे वै यज्ञं यजमानं चरीरिषः स्वर्गे लोके यजमानको हि देहि शन्न एधिद्विपदेशं चतुष्पदे यस्माद्भीषावेपिष्ठाः पलायिष्ठाः समज्ञास्थाः ततो नो अभयं कृधि प्रजाभ्यः सर्वाभ्यो मृड नमो रुद्राय मेधुषे जय तस्मै नमः तस्मै स्वाहा नमा उवेतन्वयसे आशानान्ता विश्वा आशाः यज्ञस्य हि स्थार्त्ययो इन्द्राग्ने चेतनस्य च हुताहुतस्य तृप्यतम् अहुतस्य हुतस्य च हुतस्य चाहुतस्य च अहुतस्य हुतस्य च इन्द्राग्ने अस्य सोमस्य वेदं पिबतं जुषेथाम् मा यजमानन्तमो विदतो मर्त्युधो इमाः प्रजाः मा यः सोममिमं विवाद सको सृष्टमुभयं कृतम् अनाकसस्ता वयम् इन्द्रेण प्रेषिता उप वायुष्टे अस्तगोषभोः मित्रस्ते अस्तगोषभोः वरुणस्ते अस्तगोषभोः अपाङ्क्षया ऋतस्य गर्भाः भुवनस्य गोपाश्येन अतिथयः पर्वतानां ककुभः प्रयुतो नवातारः घोषेणामेवागिश्चालयत युक्तास्थवहत देवाग्रावाण इन्दुरिन्द्र इत्यवादिशुः एन्द्रमजुच्यवः परमस्याः परावतः आस्मात् सथसात् ओरोरन्तरिक्षात् आसुभूतमसुषमुः ब्रह्मवर्चसं महासुषमुः समरे रक्षाकुस्य वधिषुः अपहतं ब्रह्मज्यस्य वाक्चत्वामनश्च श्रेणीनाम् प्राणश्चत्वापानश्च श्रेणीनाम् चक्षुश्चत्वा श्रोत्रं च श्रेणीनाम् दक्षश्चत्वा बलं च श्रेणीनाम् ओजश्चत्वा सहश्च श्रेणीनाम् आयुश्चत्वा जरा च श्रेणीनाम् आत्मा चत्वा तनोश्च श्रेणीनाम् श्रुतोऽसि श्रुतं कृतः श्रुतायुक्ता श्रुतेभ्यस्ता यमिन्द्रमाहुर्वरुणयमाहुः यं मित्रमाहुर्यमु सत्यमाहुः यो देवानां देवतमस्तपोजाः तस्मै त्वादेभ्यस्त्वा मयित्यदिन्द्रियं महद् मयि दक्षो मयि क्रतुः मयि धायि सुवीर्यम् ऋषिर्धर्मो विभातु मे आगोत्या मनसा सह विराजा ज्योतिषा सह यज्ञेन पयसा सह तस्य दोहमशीमहि तस्य सुम्नमशीमहि तस्य भक्षमशीमहि वाग्दुषाणा सोमस्य तृप्यतु मित्रो जनान् वसमित्र यस्मान्न जातः परो अन्यो अस्ति य आविवेश भुवनानि विश्वा प्रजापतिः प्रजया संविधानः त्रीणि ज्योतिगुंषि सचते षोडशी एष ब्रह्माय अर्त्र्यः इन्द्रो नाम श्रुतो गणे प्रते महे विदथे शकुंसि शकुंहरी य अर्त्र्यः प्रते मन्वे मनुषो हर्यतं मदम् इन्द्रो नाम घृतन्वयः हरिभिष्टारुसेजते श्रुतो गणार्ता विशन्तु हरिवर्पसङ्गिरः इन्द्राधिपतेऽधिपतिस्तं देवानामसि अधिपतिं माम् आयुष्मन्तं वर्चस्सन्तं मनुष्येषु कुरु इन्द्रश्च सम्राट् वरुणश्च राजा तौ ते भक्ष्यं चक्रतुरग्र एतं तयोरणभक्ष्यं भक्षयामि वाग्दुषाणा सोमस्य तृप्यतु प्रजापतिर्विश्वकर्मा तस्य मनो देवं यज्ञेन नाभ्यासम् अर्थेवा अस्य जहितः अवसानपते वसानं मे विन्द नमो रुद्राय वास्तोष्पतये आयणे विक्रमणे उद्याने यत्परायणे आवर्तने विवर्तने योगोपायितगोहवे यान्यपामित्यान्यप्रतीत्यान्यस्मि यमस्य बलिनाचरामि इहैव सन्तः प्रतिदद्यातयामः जीवा जीवेभ्यो निहरामयेमत् अनृणा अस्मिन् अनृणाः परस्मिन् तृतीये लोके अनृणाः स्याम एते भयाना उत पितृयाणाः सर्वान् पथो अनृणा आक्षीयेम इदमोनुश्रेयो वसानमागन्म शिवेनोद्या वा पृथिवी उभे इमे गोमद्धनमदश्वमदूर्ध्यस्वतु सुवीरा वीरैरनुसञ्चरेम अर्कः पवित्रगोरजसो विमानः पुनाति देवानां भुवनानि विश्वा या वा पृथिवी पयसा संविधाने हृदं दुहाते अमृतं प्रपीने पवित्रमर्को विमानः पुनाति देवानां भुवनानि विश्वा सुवर्जो दर्यशो महद् अशीमहि गाथमुत प्रतिष्ठाम् उतस्तां सीत्सविता मित्रो अर्यमा सर्वानमित्रानवधीद्युगेन बृहन्तं मामकरद्वीरवन्तम् रथन्तरे श्रेयस्व स्वाहा पृथिव्याम् वामदेव्ये श्रेयस्व स्वाहान्तरिक्षे बृहति श्रेयस्व स्वाहा दिवि बृहता स्वोपस्तम्भामि आत्मादधे यशसे वीर्याय च अस्मास्सघ्निया यूयं दधाथेन्द्रियं वयः यस्ते द्रप्सो यस्तौ दरुषः दैव्यः केतुर्विश्वं भुवनमाविवेश स नः पाह्यरिष्टिः स्वाहा अनुमा सर्वो यज्ञो यमेतु विश्वे देवा मरुतः सा मार्गः आप्रियच्छन्दागोऽसि निविदो यजोगोषि अस्यै पृथिव्यै यज्ञयम् प्रजापतेर्वर्तनिवनवर्तस्व अनुवीरैरनुराध्यामगोभिः अन्वश्रैरनुसर्वैर्पुष्टैः अनुप्रजयान्विन्द्रियेण देवानो यज्ञमृधानयन्तु प्रतिक्षत्रे प्रतिष्ठामि राष्ट्रे प्रत्यश्वेषु प्रतिष्ठामि गोषु प्रतिप्रजायां प्रतिष्ठामि भव्ये विश्वमन्याभिमावृधे तदन्यस्यामधिश्रितम् विवेच विश्वकर्मणे पृथिव्यै चाकरं नमः अस्कान्योः पृथिवीम् अस्कानुषभो विभागाः स्कन्ने मा विश्वा भुवना स्कन्नो यज्ञः प्रजनयतु अस्कानजनि प्राजनि आस्कन्नाज्जायते वृषा स्कन्नात् प्रजनिषीमहि ये देवा येषामिदं भागधेयं बभूव येषां प्रयाजा उतानुयाजाः इन्द्रज्येष्ठेभ्यो वरुणराजभ्यः अग्निहोतृभ्यो देवेभ्यः स्वाहा उदत्यानो दिवामतिः। अदितिरोत्यागमत् सा छन्दाधीमयस्करत् अपसृतः उतत्या दैव्याभिषदा छन्दस्करतो अश्विना यूजातामस्मद्रपः अपसृतः शमग्निरग्निभिस्करत् छन्नस्तपतु सूर्यः संवातो वात्वरपाः अपसृतः तदित्पदन्न विचिकेत विद्वान् यन्मृतः पुनरत्येति जीवान् त्रिवृद्यद्भुवनस्य रथवृत् जीवो गर्भो न मृतस्य जीवात् प्रत्यस्मै पिपीषते विश्वानि विदुषे भरा अरण्यवाय जग्मने अपश्चाद्दग्ध्वने नरे इन्दुरिन्दुमवागात् इन्दोरिन्द्रोपात् तस्य त इन्द्रमिन्द्रपीतस्य मधुमतः उपहोतस्योपहोतो भक्षयामि ब्रह्म प्रतिष्ठा मनसो ब्रह्म वाचः ब्रह्म यज्ञानागो हविषामाज्यस्य अतिरिक्तं कर्मणो यच्च हीनम् यज्ञः पर्वाणि प्रतिरन्येति कल्पयन् स्वाहा कृताहुतिरेतु देवान् आश्रावितमत्याश्रावितम् वषट्कृतमत्यनोक्तम् च यज्ञे अतिरिक्तं कर्मणो यच्च हीनम् यज्ञः पर्वाणि प्रतिरन्येति कल्पयन् स्वाहा कृताहुतिरेतु देवान् यद्वो देवातिपादयामि वाचाचित्प्रयतम् देवहेडनम् हरायो अस्माको अभिदुच्छुनायते अन्यत्रास्मन्मरुतस्तन्निधेतना ततम् आपस्तदुतायते पुनः स्वाधिष्ठाधीतिरुचिथा यशस्यते अयगो समुद्र उत विश्वभेषजः स्वाहा कृतस्य समुद्रपुनर्भुवः उद्वयन्तमसस्परि उदुत्यम् चक्रम् इमम् मे वरुण दत्तायामि तन्नो अग्ने सत्तन्नो अग्ने त्वमग्ने अयासि प्रजापते इमम् जीवेभ्यः परिधिम् दधामि मैषान्नुगादपरो अर्धमेतम् शतम् जीवन्तु शरदः पुरोचीः तिरो मृत्युम् दधताम् पर्वतेन इष्टेभ्यः स्वाहा वषडरिष्टेभ्यः स्वाहा भेषजम् दुरिष्टैः स्वाहा निष्कृत्यैः स्वाहा गौराद्भिः स्वाहा दैवीभ्यस्तनोभ्यः स्वाहा अर्धैः स्वाहा समृद्ध्यैः स्वाहा यत इन्द्रभयामहे ततो नो अभयम् कृधि अघवञ्छग्धितवतन्न ओतये विद्विषो विमृधोजिः स्वस्तिदा विशस्पतिः वृत्रः विमृधो वशी वृषेन्द्रः पुरएतनः स्वस्तिदा अभयङ्करः आभिर्गीर्भिर्यततो न ऊनम् आप्यायय हरिभो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुदासि भूयिष्ठभाजो अधते स्याम अनाज्ञातम् यदाज्ञातम् यज्ञस्य क्रियते मिथु अग्ने तदस्य कल्पया यथा तथम् पुरुषसंमितो यज्ञः यज्ञः पुरुषसंमितः अग्ने तदस्य कल्पया यथा तथम् यत्त्वा गत्वा मनसा तेन दक्षाना यज्ञस्य मन्वते मर्तासः अग्निष्टद्धोता कृतविद्विधानन् ऋषो देवागोर्दशो युजाति देवादेवहेडनम् देवासश्च कृमा वयम् आदित्यास्तस्मान्मामुञ्चत अतस्यर्तेन मामुता देवाजीवनकाम्यायत् वाचामृतमोदिमा अग्निर्मा तस्मादेन सह गार्हवत्यः प्रमुञ्चत दुरितायानि च कृमा करोतु मामनेन सम् अतेन द्यावा पृथिवी अतेन त्वगो सरस्वती अतान्मामुञ्चता गोहतः यदन्यकृतमारिमा सजातशगोसादुतमाजामिशगोसाद् जायसश्यगोसादुतवाकनीयसः अनाज्ञातम् देव कृतम् यदेनः तस्मात् त्वमस्मान् जातवेदो ममुग्धि यद्वाचायन्मनसा बाहुभ्यामूरुभ्यामष्ठेनभ्याम् शिष्णैर्यदमृतम् च कृमा वयम् अग्निर्मा तस्मादेन सह यद्धस्ताभ्याम् चकरकिल्बिषाणि अक्षाणाम् भग्नमुपजिघ्नमानः दूरे पश्याच राष्ट्रभृत्य तान्यप्सरसामनुदत्तां मृणानि अदेव्यम् ऋणम् यदहम् चकार यद्वादास्यम् सञ्जगाराजनेभ्यः अग्निर्मा तस्मादेन सह यन्मयि माता गर्भे सति येन शकार यत्पिता अग्निर्मा तस्मादेन सह यदा पिपेश मातरम् पितरम् पुत्रः प्रमुदितोऽधयन्। अहिगोसुतौ पितरो मया तत् तदग्ने अरुणो भवामि यदन्तरिक्षम् पृथिवीमुदद्याम् यन्मातरम् पितरम् वा जहिगोसिम अग्निर्मा तस्मादेन सह यदाशसा निशसा यत्पराशसा यदेनश्च यत्पुराणम् अग्निर्मा तस्मादेन सह अतिक्रामामि दुरितं यतेनः जहामि रिप्रम् परमे सधस्थे यत्र यन्ति सुकृतो नापि दुष्कृतः तमारोहामि सुकृतान्न लोकम् त्रिते देवा अमृतदैततेनः त्रित एतन्मनुष्येषु मामृजे ततो मायिति किञ्चिदानुषे अग्निर्मा तस्मादेन सह गार्हपत्यः प्रमुञ्चतो दुरितायानि च कृमा करोतु मामनेन सम् दिविजाता अप्सुजाताः या जाता ओषधीभ्यः अथो या अग्निजा आपः तानः शुन्धन्तु शुन्धनीः यदा पोनक्तम् दुरितम् जराम यद्वादिवानोतरम् यत्पुराणम् हिरण्यवर्णास्तत उत्पुनीतनः इमम् मे वरुण दत्तायामि तन्नो अग्ने सत्तन्नो अग्ने तमग्ने अयासि यत्ते ग्रावृण्णादिच्छुदुः सोमराजन् प्रियाण्यङ्गानि स्वधिता परोगंषि तत्सन्धत्स्वाज्येनोतवर्धयस्व अनागसो अधमित्सङ्क्षयेम यत्ते ग्रावा बाहुच्युतो अतिच्यमुः नरो यत्ते तदुहद्दक्षिणेन तत्ताप्यायताम् दत्ते निष्ठ्यायताम् देव सोम यत्ते त्वजम् विभिदर्यच्च योनिम् यदास्थानात् प्रच्युतो वेन सित्मना त्वया तत्सोमगुप्तमस्तु नः सा नः सन्धासत्तरमे व्योमन् अहाच्छरीरम् वयसा समेत्य अन्योन्यो भवति वर्णो अस्य तस्मिन् वयमुपहूतास्तव स्मः आनो भज सदसि विश्वरूपे ऋजक्षाः सोम उत शुश्रुगस्तु मानो विहासीद्गिर आवृणानः अनागास्तनुवो वावृधानः आनो रूपम् वहतु जायमानः उपक्षरन्ति जुह्वो घृतेन प्रियाण्यङ्गानि तव वर्धयन्तीः तस्मै ते सोम नम इद्दुषच्च उपमाराजन् सुकृते पयस्व सम्प्राणापानाभ्यागो समुचक्षुषा त्वम् सद्गुश्रोत्रेण गच्छस्व सोमराजन् यत्र आस्थितकोशमुदत्ते अस्तु जानीतान्नः सङ्गमने पथीनाम् एतम् जानीतात् परमे व्योमन् मृगास्तथस्थावितरूपमस्य यदागच्छात् पथिभिर्देवयानैः इष्टापूर्ते कृतादाविरस्मै अरिष्टो राजन्नगतः परेः नमस्ते अस्तु चक्षसे रघूयते नाकमारोह सह यजमानेन सूर्यम् गच्छतात् परमे व्योमन् अभूर्देवस्य पितावन्योरुणः इदानीमह्नोपवाच्योर्भिः प्रियो रत्नाभरिमानवेभ्यः श्रेष्ठन्नो अत्र द्रविणम् यथा दधत् उपनो मित्रावरुणा विहारम् अन्नादीध्याथामिहनः सखाय आदित्यानाम् प्रसिद्धिर्हेतिः उग्राशितापाष्ठाधविषा परिणो वृणक्तु आप्यायः ससन्ते यद्दीक्षे मनसा यच्च वाचा यद्वा प्राणैश्चक्षुषा यच्च श्रोत्रेण यद्रेतसा मिथुनेनाप्यात्मना अध्यो लोकादिधिरेतेन्द्रियम् शुक्रादीक्षायै तपसो विमोचनीः आपो विमोक्तेर्मयते च इन्द्रियम् यदृजासाम् नायदुषाम् पशूनाम् चर्मणो हविषादिदीक्षे यच्छन्दोभिरोचधेभिर्वनस्पतौ अध्यो लोकादिधिरेते च इन्द्रियम् शुक्रादीक्षायै तपसो विमोचनीः आपो विमोक्तेर्मयते च इन्द्रियम् येन ब्रह्म येन क्षत्रम् येनेन्द्राग्ने प्रजापतिः सोमो वरुणो येन राजा विश्वे देवार्षयो येन प्राणाः अध्यो लोकादिधिरेते च इन्द्रियम् शुक्रादीक्षायै तपसो विमोचनीः आपो विमोक्तेर्मयते च इन्द्रियम् अपां पुष्पमस्योषधीनागोरसः सोमस्य प्रियम् धाम अग्नेः प्रियतमगो हविस्वाहा अपां पुष्पमस्योषधीनागोरसः सोमस्य प्रियम् धाम इन्द्रस्य प्रियतमगो हविस्वाहा अपां पुष्पमस्योषधीनागोरसः सोमस्य प्रियम् धाम विश्वेषाम् देवानाम् प्रियतमगो हविस्वाहा वयगो सोमव्रते तव मनस्तनोष पिप्रतः प्रजावन्तो अशीमहि देवेभ्यः पितृभ्यः स्वाहा सौम्येभ्यः पितृभ्यः स्वाहा कव्येभ्यः पितृभ्यः स्वाहा देवास इहमादयध्वम् सौम्यास इहमादयध्वम् कव्यास इहमादयध्वम् अनन्तरिताः पितरः सौम्याः सोमपीठात्। अपैतु मृत्युरमृतम् न आगन् वैवस्वतो नो अभयम् कृणोतु पर्णम् वनस्पतेरिव अभिनश्येतागोरैः सचदान्नश्यचेपतिः परमृद्धो अनुपरेहि बन्धान् यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीमि मानः प्रजागोरीरिषो मोत वीरान् इदमूलश्रेयो वसानमागन्म यद्गोजिद्धनजिदश्वजिद्यत् पर्णम् वनस्पतेरिव अभिनश्येयतागोरैः सदतान्नश्यचेपतिः श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। हरिः ओम्। गोविन्द हरि गोविन्द।